ओम श्री महागणाधिपते नमः, श्री गुरुभ्यो नमः, श्री माते नमः। नृसिंह कवचम एंतो महिमगल स्तोत्रम। नृसिंह कवचम दीनिनी भक्तितो पठिंचिन विन्न सकल पापालु हरिंचबड़ताई। सत्संतानं कलुगुतुंदी, ऐश्वर्यं लभिस्तुंदी, सर्वत्रा विजयं सिद्धिस्तुंदी, आयुर आरोग्यालतो वर्धिल्लुतारनी पेद्दलु चेप्तुन्नारु। शुभमस्तु। మీరు మొదటిసారిగా నా ఛానల్ చూస్తున్నట్టయితే మీరు సబ్స్క్రైబ్ చేసుకుని అందరికీ షేర్ చేసి సహకరించండి। నా ఛానల్లో ఆల్రెడీ వివిధ స్తోత్రాలు చేసి పెట్టాను, వాటిని విని భగవంతుని కృపకు పాత్రలు కండి, వివిధ రకాల ప్రయోజనాలను పొందండి। థాంక్ యూ। శ్రీ నృసింహ కవచం। నృసింహ కవచం వక్షే ప్రహ్లాదేనోదితం పురా, సర్వరక్షాకరం పుణ్యం सर्वोपद्रवनाशनम्, सर्वसंपत्करं चैव सर्वमोक्षप्रदायकम्, ध्यात्वा नृसिंहदेवेशं हेमसिंहासनस्थितं, विवृतास्यं त्रिनयनं शरदिन्दुसमप्रभं, लक्ष्म्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितं, चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितम्, सरोजशोभितोरस्कं रत्नकेयूरमुद्रितं, तप्तकाञ्चनसङ्काशं पीतनिर्मलवासनम्, इन्द्रादिसुरमौलिस्थ स्फुरन्माणिक्यदीप्तिभिः, विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः, गरुत्मता सविनयं स्तूयमानं मुदान्वितम्, स्वहृत्कमलसंवासं हृत्वातकवचं पठेत्, नृसिंहो मे शिरः पातु लोकरक्षात्मसंभवः, सर्वगोपिस्तम्भवासः फालं मे रक्षितु ध्वनिं, नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः, स्मृतिं मे पातु नृहरिर्मुनिर्वर्यस्तुतिप्रियः, नासां मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः, सर्वविद्याधिपः पातु नृसिंहोरसनां मम, वक्त्रं पात्विन्दुवदनः सदा प्रह्लादवन्दितः, नृसिंहः पातु मे कण्ठं स्कन्दौ भूभरणां तकृत्, दिव्याश्रशोभितभुजो नृसिंहः पातु मे भुजौ, करौ मे देववरदो नृसिंहः पातु सर्वतः, हृदयं योगी साध्यश्च निवासं पातु मे हरिः, मध्यं पातु हिरण्याक्ष वक्षकुक्षिविदारणः, नाभिं मे पातु नृहरि स्वनाभि ब्रह्मसंस्तुतः, ब्रह्माण्डकोटयः कट्यां यस्यासौ पातु मे कटिं, गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपधृक्, ऊरु मनोभवः पातु जानुनी नररूपधृक्, जङ्घे पातु धराभार हर्ता योऽसौ नृकेसरी, सुरराज्यप्रदः पातु पादौ मेनु हरीश्वरः, सहस्रशीर्षा पुरुष पातु मे सर्वशस्तनम्, महोग्रपूर्वतः पातु महावीराग्रजोऽग्नितः, महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतौ, पश्चिमे पातु सर्वेशो दिशि मे सर्वतोमुखः, नृसिंह पातु वायव्यां सौम्यां भूषणविग्रहः, ईशान्यां पातु भद्रो मे सर्वमङ्गलदायकः, संसारभयदः पातु मृत्योर्मृत्युन्नृकेसरी, इदं नृसिंहकवचं प्रह्लादमुखमण्डितं, भक्तिमान्यपटे नित्यं सर्वपापैर्प्रमुच्यते, पुत्रवान्धनवान् लोके दीर्घायुरुपजायते, यं यं कामयते कामं तं तं प्राप्नोत्य संशयं, सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत्, भूम्यन्तरिक्षदिव्यानां ग्रहाणां विनिवारणं, वृश्चिकोरगसम्भूत विषापहरणं परं, ब्रह्मराक्षसयक्षाणां दूरोत्सारणकारणं, भूर्जे वातालपत्रे वा
कवचं लिखितं शुभं करमूले धृतं येना सिद्धेयु कर्म सिद्धयः देवासुर मनुष्येषु स्वं स्वमेव जयं लभेत् एकसंध्यं त्रिसंध्यं वा यः पठे नियतो नरः सर्वमंगलमांगल्यं भुक्तिं मुक्तिं च विन्दति द्वात्रिंशतिसहस्राणि पठेद्युत्तात्मनां नृणां कवचास्यास्य मन्त्रस्य मन्त्रसिद्धिप्रजायते अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणं तिलकं विन्यसेद्यस्तु तस्य ग्रहभयं हरेत् त्रिवारं जपमानस्तु दत्तं वार्यभिमन्त्रच प्राशयेद्यो नरो मन्त्रं नृसिंहध्यानमाचरेत् तस्य रोगा प्रणश्यन्ति ये च सुहोक्षुसंभवाः किमत्र बहुनोक्तेन नृसिंहसदृशो भवेत् मनसा चिन्तितं यत्तु स तच्चाप्नोत्य संशयम् गर्जन्तं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हटन्तं रूप्यन्तं तापयन्तं दिविभुवि दितिजं क्षेपयन्तं क्षिपन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं भरन्तं वीक्षन्तं कूर्णयन्तं शरनिकरशतैर्दिव्यसिंहं नमामि इति श्रीब्रह्माण्डपुराणे प्रह्लादोक्तं श्रीनृसिंहकवचं सर्वं श्रीकृष्णार्पणमस्तु।